अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां यो नित्यवज्रवदां भुजयुग्मरुक्मां सैदरानिर्णायमेने गुरु भगवतो सिद्धेकसिद्धो ओम देवस्य गृहे गृहे देवस्य देवस्य गृहे गृहे मनयो मनयो गृहे गृहे मनयः मनयो वसन्ति वसन्ति मनयो मनयो वसन्ति वसन्ति देवानां देवानां वसन्ति वसन्ति देवानां देवानां कवयः कवयो देवानां देवानां कवयः कवयः पार्थिवासः पार्थिवासः कवयः कवयः पार्थिवासः इदं मे मे सुमनस्य मानौ मे सुमनस्य मानौ दिवि दिवि सुमनस्य मानौ दीर्घमायुर्दीर्घं अग्निरोषिणी भव आदित्याय देवो भव विष्णवः श्रीमान् भव ब्रह्मैदाय भव धान्यं धनं वसुमतलाभं सदसंवत्सरं दीर्घमायुः छायाउषाहुं किञ्चित्समिखानिस्मरणस्य हस्तगामे सिद्धस्तु मनोभीष्टवसिद्धस्तु एवानस्य प्रकाशस्तु भगवद्दर्शनपराप्राप्तिरस्तु